कदाचित् गोपालान् विहितमखसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छः को वायं जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननुविधेयो मघवतो मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचं पितुरयि भवानाः सरसं धिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिम् इन्द्राय ददते इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाः ननु धरणिदेवाः क्षितितले ततस्तेऽप्याराध्याः इति जगदिथत्वं निजजनान् भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुरुच्चैः क्षितिभृते व्यधुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादशैलात्मा बलिमखिलमाभेरपुरतः अवोचश्चैवं तान् किमिह वितथं मे निगदितं गिरीन्द्रो नन्वेषः स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानीत्युक्ताः जहृषुरखिला गोकुलजुषः परिप्रीतायाताः खलु भवदुपेता व्रजजुषो व्रजं यावत्तावन्निजमखविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसाक्रान्तहृदयो न सेहे देवेन्द्रः त्वदुपरचितात्मोन्नतिरपि मनुष्यत्वं यातो मधुभिदपि देवेष्वविनयं विधत्ते चेत् नष्टस्त्रिदशसदसाङ्कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं स किल मघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः प्रतस्तेऽन्यैः अन्तर्दहनमरुदाद्यैर्विहसितो भवन्मायानैव त्रिभुवनपते मोहयति कम् सुरेन्द्रः क्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनाथं कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीशा प्रणुतमुरवैरिन्मम गदान् 62-63 दशकासु टुगेदर् ददृशिरे किल तत्क्षणमक्षतस्तनितजृम्भितकम्पितदिक्तटाः सुषुमया भवदङ्गतुलां गताः व्रजपदोपरिवारिधरास्त्वयां श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।
सर्वं श्रीकृष्णार्पणमस्तु। सर्वे जना सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु।